निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। एतावत्पर्यन्तम् आसीत् गन्धसमानाधिकरण द्रव्यत्वापरजातिमत्वस्य विवक्षितत्वात् ननु जलादावपि गन्धप्रतीतेः अतिव्याप्तिः इति चेत् न अन्वयव्यतिरेकाभ्यां पृथिवीगन्धस्यैव तत्र भान अङ्गीकारात्। पृथिवीभागगन्धः तत्र भासते चेत् केन सम्बन्धेन वर्तते इति अङ्गीक्रियते चेत् स्वसमवायि संयुक्तत्वसम्बन्धेन एव सम्बन्धः एकार्थसमवायः इति उच्यते। अतः तत्र परम्परासम्बन्धः इति तत्र साक्षात् संबंधः परंपरा संबंधः संयोगः समवायः इत्येतादृशसम्बन्धाः साक्षात् संबन्धाः इति उच्यन्ते। इत्येतत् प्रैमरी रिलेशनशिप सेकेंडरी रिलेशनशिप। प्रैमरी रिलेशनशिप इति एतत् तदेव प्रधानं। सेकेंडरी रिलेशनशिप इति यदुच्यते तत् किञ्चिदिव हलो तत् किञ्चिदिव स्पष्टमेव परन्तु अस्पष्टमिति न उच्यते। परन्तु तत्र संस्कृतभाषायां विशिष्य न्यायशास्त्रे अननुगतम् इति एकः शब्दः उच्यते। इट् इस् नाट् हैली डिफैन्ड। यथा इदानीं संयोगः समवायः इति एवं स्पष्टतः सम्बन्धानाम् उल्लेखः भवति, परम्परासम्बन्धानां तु तत्र एवमेव इति नियमः नास्ति। एतावन्तः एव सम्बन्धाः वर्तन्ते इति वा एतादृशाः एव सम्बन्धाः इति वा निर्बन्धो नास्ति। अतः तत्र परम्परासम्बन्धास्तु अननुगताः इति संस्कृतभाषा न्यायशास्त्रे एकः शब्दः उच्यते। अस्माकम् आचार्यैः उच्यते स्म परम्परासम्बन्धेन सर्वं सर्वत्र भवितुमर्हति। अतः तत्र अन्वयव्यतिरेकाभ्यां पृथिवीगन्धस्यैव तत्र भान अङ्गीकारात्। लक्षणपरिष्कारदृष्ट्या तु तत्र गन्धनिष्ठाधेयतानिरूपित अधिकरणत्वम् इति प्रथमम्। तदुपरि तादृशगन्धनिष्ठा अधेयता समवायसम्बन्धावच्छिन्ना। समवायसम्बन्धेनैव गन्धः तत्र यत्र वर्तते सा पृथिवी इत्यर्थः। एवं समवायसम्बन्धावच्छिन्ना गन्धनिष्ठा अधेयता इति कथनेन कस्य व्यावृत्तिः इति चेत् कालिकसम्बन्धेन गन्धादिकमादाय कालादौ अतिव्याप्तिः नास्ति। मया पूर्वमेव उक्तम्। कालेऽपि गन्धः वर्तते, इदानीं गन्धः इति प्रतीत्या इति ग्रन्थे लिखन्ति। सर्वाधारः कालः इति प्रतीति नियमानुरोधेन इदानीं गन्धः वर्तते इति प्रतीतिरस्ति वा न वा अस्माकम्? इदानीं गन्धः वर्तते इति चेत् कोऽर्थः? गन्धः काले वर्तते इत्यर्थः। गन्धः कुत्र वर्तते चेत् तस्मिन् काले इति वदामः खलु। अस्मिन् काले इदानीम् इत्येतत् कोऽर्थः? तत्र अस्मिन् काले इत्यर्थः। इदं शब्दस्य उपरि दानीम् इति प्रत्ययः इति मन्ये। तत्र अस्मिन् इति अस्मिन् चेत् कोऽर्थः? अस्मिन् काले इत्यर्थः। सर्वैकान्यतिं यत्तदः काले दा इति कदा सर्वदा इति तद्वत् दानीं च इति वा किमपि सूत्रम् इदानीं न स्मर्यते। परन्तु सर्वदा कदा इति दा यथा इदानीम् इति तदानीम् इति एवं रीत्या दानीं च इति सूत्रं वर्तते इति स्मर्यते। पाणिनिसूत्रं पश्यन्तु। इति चेत् सर्वमपि तत्र सम्यक् निरूपणीयं भवति न्यायशास्त्रे। इदानीं गन्धः वर्तते इति प्रतीत्या काले गन्धः वर्तते इति कथं ज्ञायते अथवा कथं समर्थयितुं शक्यते इति प्रश्नः क्रियते चेत् तदानीं किं वक्तव्यम्? इदानीम् इत्येतत् कोऽर्थः? अस्मिन् काले इत्यर्थः। अस्मिन् काले इति कथनेन किं ज्ञायते?
चेत् कालः इति तत्र इदं शब्दवाच्यः प्रत्ययस्य अधिकरणत्वमर्थः एवञ्च काले गन्धः वर्तते इति इदानीं गन्धो अस्ति इति वाक्यस्य अर्थः काले गन्धः केन सम्बन्धेन वर्तते वर्तते वा न वा चेत् अयं प्रामाणिकी प्रतीतिः वा इयम् अथवा तत्र भ्रान्त्यात्मिका प्रतीतिर्वा चेत् प्रामाणिकी प्रतीतिरेव एवम् इदानीं गन्धः वर्तते इति प्रामाणिकप्रतीतेः सद्भावात् अबाधितप्रतीतेः सद्भावात् इति लिखन्ति एवञ्च अस्मिन् काले गन्धः इत्येतत् कालः गन्धस्य आधारः गन्धः काले आधेयः तस्मात् गन्धनिष्ठाधेयत्वानुरूपे अधिकरणत्वं कालेऽपि वर्तते देशेऽपि तुल्यन्यायेन तन्न लिखन्ति देशेऽपि अत्र गन्धः वर्तते चेत् तत्र चेत् घटे इति भवति चेदपि घटः अपि देशविशेषः इति स्वीक्रियते घटस्य घटत्वेन भानं यदा तदानीं तत्र समवायसम्बन्धेन गन्धः वर्तते घटस्य देश उपाधिरूपेण यदा भानं न घटत्वेन किन्तु देशोपाधिरूपत्वेन यदा भानं घटस्य तदानीं घटे दैशिकविशेषणता सम्बन्धः इति शब्दः उच्यते सर्वाधारः कालः इति न्यायेन कालिकविशेषणता सम्बन्धेन अथवा कालिकसम्बन्धेन इति उच्यते एवं न्यायशास्त्रे कालीनसम्बन्धेन इत्यपि बहुषु स्तरेषु प्रयोगः दृश्यते कालेन सम्बन्धः तत्र अप्रामाणिकः प्रामाणिकः बहुविध चर्चा इदानीं मास्तु सर्वाधारा दिक् इति सर्वाधारः कालः इति यथा तद्वत् सर्वाधारा दिक् सर्वाधारा दिक् चेत् तत्र अत्र घटः अत्र गन्धः वर्तते इति उच्यते घटम् उद्दिश्यैव उच्यते चेदपि अत्र इति सामान्यतया तत्र देशविशेषं मनसि निधाय घटः स्वीक्रियते चेत् तदानीं तत्र सर्वाधारता प्रयोजकदैशिकविशेषणता सम्बन्धेन इति उच्यते दैशिकविशेषणता सम्बन्धेन घटे कालः वर्तते घटे गन्धः वर्तते यदा घटस्य देशविशेष रूपेण भानम् अथवा पटेपि वर्तते सर्वत्रापि वर्तते कालिकसम्बन्धेन यः यत्र कुत्रापि भवितुमर्हति कुतः तत्र जन्यानां कालोपाधित्वं मूर्तानां दिगुपाधित्वम् इति प्रधानौ द्वौ नियमौ यः कोऽपि पदार्थः जायते चेत् सः कालोपाधिर्भवति यथा उदाहरणम् अतीव सुलभम् उदाहरणं दीयते चेत् यथा जार्ज बुश इति आसीत् अमेरिका देशस्य अध्यक्षः अस्माभिः किमुच्यते ड्यूरिंग द रेजिम ऑफ जॉर्ज बुश ड्यूरिंग द reign of Obama इति चेत् फ्रॉम 2008 to 2016 2009 to 2016 इति ओबामा इत्यस्य कालस्य तत्र तस्य किम् अधिकारकालः तद्वत् इदानीम् अत्र फोन वर्तते अस्य अयमपि कालोपाधिर्भवति कथं probably it was manufactured in 2015 and it will be stay there till 2025 अयम् एकः कालस्य उपाधिः अतः अस्मिन् इति उच्यते चेत् कालोपाधिरूपेण इदं वस्तु स्वीकर्तुं शक्यते अतः जन्यानां कालोपायनं सर्वं न्यायशास्त्रे अत्यन्त फंडामेंटल विषयः प्रायः इदं सर्वं बहवो विद्वांसः न वदन्ति सर्वे जानन्ति परन्तु दे डोंट एम्फसाइज दीस् पॉइंट्स अग्रिम अवच्छेदक अवच्छिन्न इति परिष्कारादिकम् उक्त्वा अग्रे गच्छन्ति न जानन्ति इति न एतदुपरि तत्र विशेषतः अवधानं न दीयते वस्तुतः येषु दिनेषु एतदेव अधिक अवधानेन वक्तव्यमपि
एतत् कियत् चिन्तनम् एतस्मिन् विषये कृतम् इति। इदानीं गणितशास्त्रे को वा भेदः वर्तते पाश्चात्यानां चिन्तने अस्माकं चिन्तने इति प्रश्नः उदेति सर्वदा। तत्र यद् भवता उक्तं तदेव कुत्रचित् प्रामाण्यं वहति अत्र अथवा प्राधान्यं वहति। यतोहि 2D ऑब्जेक्ट 3D ऑब्जेक्ट इति त्रिविमा आकाशः द्विविमा आकाशः इति उच्यते। तत्र 2D ऑब्जेक्ट परफेक्ट ऑब्जेक्ट्स एक्सिस्ट इति ते सर्वदा वदन्ति इन फॉर्मल मैथमेटिक्स। तत्र किं जायते 2D object is something which doesn't have thickness iti te vadanti. That is the ideal object adhuna atra nasti. तथा किमपि न मन्यते अस्माकं गणितशास्त्रे। सर्वदा ते वदन्ति तत्र तृतीयमानम् इत्युक्ते तत् थिक्नेस् इति यदुच्यते तद् अतीव सूक्ष्मम् इति कारणात् न गण्यते, किन्तु तत्तु सर्वदा अस्ति एव इति स्पष्टतया क्रियाक्रमकर्यां लिखितमस्ति एकत्र। अतः तादृश तद् केवलं बुक्किश् स्टेट्मेंट तस्य मुख्यत्वं नास्ति इति न, अस्माकं प्रत्यक्ष अनुमानाभ्यां यदि सिद्ध्यते तदपि अस्माभिः अङ्गीक्रियते इति मुख्य भेदः वर्तते अस्माकं गणितशास्त्रे इति प्रतिपादयन्ति। अतः एतत् सर्वम् इदानीं बहु मुख्यतया वक्तव्यं विद्वद्भिः इति मम अभिप्रायः। वास्तवं अतः तत्र जन्यानां कालोपाधिक्यम् इति मूर्तानां दिकुपाधिक्यम् इति। मूर्तवस्तूनि यानि वर्तन्ते मूर्तानि तत्र आकारवन्ति इति साधारणतया स्वीकर्तुं शक्यते। मूर्तत्वं किन्ना मूर्तत्वम् इत्येतत् अपकृष्टपरिमाणवत्वम् इति साधारणतया उच्यते। परन्तु अपकृष्टपरिमाणम् इत्येतत् तत्र षट्परमाणुभिः मिलित्वा त्रेणुकम् इति यदुच्यते तदारभ्य परममहत्परिमाणरूप आकाशात् पूर्वतनपरिमाणानि यानि वर्तन्ते तानि सर्वाण्यपि अपकृष्टपरिमाणानि। परन्तु तत्र तथा उच्यते चेत् किञ्चिदिव ज्ञाने क्लेशः। अतः साधारणतया अस्माभिः किमुच्यते चेत् दट् विच् हेस् डैमेन्शन्स् आर् दट् विच् हेस् अ शेप् आर् आकारः एवं रीत्या इदं सर्वं मूर्तम्। मूर्तानां दिगुपाधित्वम्। एकः प्रश्नः तत्र अपकृष्टपरिमाणत्वम् इति भवता उक्तं। परिमाणवत्वम् इति क्षम्यतां परिमाणवत्वम्। अपकृष्टपरिमाणम् इत्युक्ते कोऽर्थः तत्र? तदेव उक्तम्। अपकृष्टपरिमाणम् इत्येत् आकाशकालदिगादिविभुपदार्थेषु विद्यमानपरिमाणं परममहत्परिमाणम् इति उच्यते। तदपेक्षया अल्पं परिमाणं यत्र वर्तते तत्सर्वम् अपकृष्टपरिमाणम् इति उच्यते। अस्माकम् आचार्याः स्वारस्येन वदेयुः परममहत्परिमाणम् इति उच्यते चेत् तत्र परिमाणं नास्ति इत्यर्थः। आकाशः कालः दिक् आत्मा मनः मनः न आकाशः कालः दिक् आत्मा एतेषु चतुर्षु द्रव्येषु परममहत्परिमाणं वर्तते विभवः इति उच्यन्ते। किन्नाम विभुत्वम् इति उच्यते चेत् सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वम् इति उच्यते। सर्वमूर्तद्रव्यसंयोगः वर्तते तेषां। मूर्तद्रव्याणि चेत् पुनः तदेव मूर्तद्रव्याणि कानि चेत् किन्नाम मूर्तत्वम् इति। तदेव मया उक्तम् आकारवत्वम् इति स्वीकर्तुं शक्यते। परन्तु आकारवत्वम् इति उच्यते चेत् तार्किकरीत्या केचन क्लेशाः आगच्छेयुः, आक्षेपाः आगच्छेयुः। अतः अपकृष्टपरिमाणवत्वम्। अपकृष्टपरिमाणं नाम किम् चेत् परममहत्परिमाणं विहाय अन्यत् परिमाणं सर्वम् अपकृष्टपरिमाणम्। एवम् अन्यदपि एकम् आकाशः यद्यपि विभुः इति सर्वमूर्तद्रव्यसंयोगी इति उच्यते, कालः दिक् आत्मा इति, परन्तु एतेषाम् आवृत्तिपदार्थत्वेनापि ग्रहणम्। किं भोः आकाशः न वर्तते वा इत्येतत् आवृत्तिपदार्थः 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 इति उच्यते। आवृत्तिपदार्थः चेत् असत्पदार्थः इति न अर्थः। सूक्ष्मः भेदः वर्तते। वृत्तित्वम् चेत् आधेयता इत्यर्थः भवद्भिः ज्ञायते। इदानीम् आधारादेयभावः सम्यक् परिचितः भवतां इदानीं। यथा फलके पुस्तकम् इति उच्यते चेत् फलकम् आधारः, आधारभूतं, पुस्तकम् आधेयम्।
तत्र घटं तत्र पृथिवीमात्रवृत्तिः इत्यादिषु तदेव वर्तते खलु? तदेव वृत्तित्वं नाम आधेयता। इदानीम् आकाशादिः अवृत्तिपदार्थः इति उच्यते चेत् तस्य अभिप्रायः कः इत्येतत् आकाशः फलके वर्तते इति वदामि इति चिन्तितम्। घटः फलके अस्ति, घटः भूतले अस्ति इति प्रयोगः सरसः साधुः वस्तुनुगुणः सर्वम्। घटः फलके वर्तते अथवा फलकस्य उपरि वर्तते इति उच्यते चेत् करालरी आङ्ग्लभाषायां यदुच्यते अर्थात् सिद्धः विषयः घटः फलकस्य पार्श्वे नास्ति, फलकस्य तत्पार्श्वे नास्ति, फलकस्य अधः नास्ति इत्यर्थः लभ्यन्ते वा न वा? एकत्र आधेयः चेत् तत् पार्श्वभागे नास्ति इत्यर्थः सहजतया लभ्यते। तद्वत् आकाशः भूतले वर्तते इति वक्तुं शक्यते वा इति न वक्तुं शक्यते। अतएव अस्माभिः किमुच्यते आकाशः सन् इति, आकाशः वर्तते इति न उच्यते। वर्तते इत्येतत् वृत्तित्वं, वृत्तित्वं च आधेयता। आकाशः आधेयः इति आधारः कः इति प्रश्नः आगच्छति। आकाशः घटे वर्तते इति प्रयोगः श्रूयते खलु? घटे वर्तते इति न वक्तव्यम्, अतएव मया उक्तं घटे वर्तते इति न वक्तव्यम्। घटे वर्तते चेत् पटे घटे कुत्र वर्तते अन्तः वर्तते चेत् घटात् बहिः नास्ति इति अर्थः आगच्छति। सर्वं वाक्यं सावधारणम् असति बाधके। इदानीं जलं कुत्र वर्तते चेत् घटे वर्तते इति वदामः। घटस्य अन्तर्भागे वर्तते, पार्श्वभागे वर्तते वा बहिर्वर्तते वा चेत् नास्ति। बहिः अन्यत्र बहिः अन्यत् स्यात्, विचारः प्रकृते इदानीम्। अतः वृत्तित्वम् इति यत् उच्यते तदन्यते, सत्त्वम् इति वर्तते तदन्यते। वृत्तित्वम् इत्येतत् it limits the terms of existence. सत्त्वम् इत्युच्यते चेत् तत्र तथा नास्ति। आकाशः सन् इति, आकाशः वर्तते इति केचन प्रयोगं कुर्युः। In the strict sense of the term, it is not allowed. अतः एते सर्वेपि पदार्थाः आकाशः, कालः, दिक्, आत्मा एवं मनः अपि अवृत्तिपदार्थः, परमाणुरपि अवृत्तिपदार्थः। कुतः चेत् तस्य आधारः नास्ति इति उच्यते। स विचारः अतीव महान् विचारः, पश्चात् उच्यते। एवञ्च प्रकृते प्रश्नः कालोपाधित्वमिव दिक् उपाधित्वं नाम देश उपाधित्वम् अथवा देशस्य उपाधि इति। देशस्य मूर्तवस्तूनि यानि तानि सर्वाण्यपि देशस्य उपाधयः भवन्ति। नाम दिक् नाम डैरेक्षन् इति न। दिक् इति डैरेक्षन् इति उच्यते। तत्र एकः अंशः वर्तते प्रधानः, आकाशस्य दिशः च कन्फ्यूषन् न कर्तव्यम्। इदानीं तत्र स्पेस् इति यदुच्यते तदेव देशशब्देन उच्यते। यद्यपि आकाशः इति अवकाशः इति स एव देशशब्देन उच्यते इति बहवः मन्यन्ते, तथा नास्ति। परन्तु अतिसूक्ष्मत्वात् आकाशशब्देनापि व्यवहारः क्रियते, देशशब्देनापि व्यवहारः क्रियते। परन्तु न्यायशास्त्रे स्पष्टतः आकाशस्य अङ्गीकारः किमर्थः इत्येतत् शब्दसमवायिकारणतया आकाशस्य सिद्धिः। शब्दः भवेत् चेत् यथा इदानीं एवं शब्दः भवेत् चेत् प्रथमम् अनयोः हस्तयोः अवकाशः मध्ये अवकाशः चेत् एवं भवत्येव आकाशः तत्र शब्दः भवति इति उच्यते। इदानीं वैज्ञानिकदृष्ट्या कथम् इत्यादि विचारास्तु अनन्तरं कर्तव्यः, आकाशप्रकरणे कर्तुं शक्यते। परन्तु शब्दगुणकम् आकाशम्, शब्दाख्यः विशेषगुणः यत्र वर्तते सः आकाशः इति शब्दसमवायिकारणतया आकाशस्य सिद्धिः। मुक्तावलीग्रन्थे एकैकस्यापि द्रव्यस्य द्रव्यत्वेन कथं साधनम् इति तत्र विशेषतः विचारः भवति। कालः इति कथं सिद्ध्यति? गतेन्द्रियः खलु।
इति चेत् तत्र ये ये व्यवहाराः श्वः ह्यः परश्वः परह्यः इति प्रतिदिनं प्रत्येकस्मिन्नपि वाक्ये कालविचारः इति एम्बेडेड्। तथा इदानीम् आगच्छ ऐ विल् कम् इति उच्यते, ऐ विल् कम् इत्येतत् भविष्यत्कालः, तत्र भविष्यत् टेन्स् इस् फ्यूचर् टेन्स् इस् एम्बेडेड्। I came इति उच्यते चेत् past tense is embedded. What is past? इति चेत् ज्ञानजनकशब्दप्रयोगः व्यवहारः क्रियते। व्यवहारः नाम ज्ञानजनकशब्दप्रयोगः। शब्दप्रयोगः कर्तव्यश्चेत् तस्य ज्ञानम् आवश्यकम्। तस्य ज्ञानं कदा भवति? वस्तुनः सद्भावे खलु ज्ञानं भवति, असद्वस्तुनः ज्ञानं कथं भवति? अतः तत्र कालादि अतीतानागति व्यवहाराश्रयतया कालस्य सिद्धिः। कालः देशः इति अतएव टाइम एंड स्पेस विना किमपि न भवति खलु। न कापि क्रिया जायते, न कोऽपि व्यवहारः कर्तुं शक्यते, न किमपि ज्ञानं भवति। यथा जानामि इति वदामि, जानामि इति उच्यते चेत् तत्र प्रेजेंट टेन्स is embedded in the pratyaya. जानामि इति ज्ञाधातोः उपरि ज्ञावबोधने इति धातोः उपरि तत्र तत्र किं तिप् प्रत्ययः, तिप्तस्जि सिप्तस्थ मिप् प्रत्ययः। तत्र लट्लकार प्रत्ययत्वात् लट्लकारे प्रयोगः क्रियते चेत् तत्र वर्तमाने लट् इति पाणिनिः। तस्मात् इट इज एम्बेडेड। काल there cannot be any usage in any language for that matter where time and space are not embedded. तथा जानामि इति उच्यते चेत् ज्ञानाश्रयः अहम्। तत्रापि बहु एकैकस्मिन् विषये यथा इदानीं जानामि इति उच्यते चेत् ज्ञानाश्रयः अहम् इत्येते ज्ञा इति धातोः ज्ञानमर्थः, ज्ञाधातोः ज्ञानमर्थः, आख्यातस्य आश्रयत्वमर्थः इति वक्तव्यं, कृतिरर्थः इति न वक्तव्यम्। कुतः कृतिरर्थः इति न वक्तव्यम् इति चेत् कुतः न वक्तव्यम्? भर्तारेण कुतः न वक्तव्यम् इति चेत् तत्र शंकराचार्याणाम् एका उक्तिः वर्तते, अत्यन्तं प्रधाना। अयं दर्शनशास्त्रसम्बन्धी चेत् दार्शनिको विषयः, नव्यन्यायग्रन्थेषु न लिख्यते। ज्ञानं प्रमाणतन्त्रं न तु पुरुषतन्त्रम्। ज्ञानं प्रमाणतन्त्रं न तु पुरुषतन्त्रम् इत्येतत् कोऽर्थः? ज्ञानं प्रमाणाधीनं न तु पुरुषाधीनम्। तदनुगुण प्रमाणं प्रमाकरणं भवति चेदेव तत्र ज्ञानं भवितुमर्हति। इदानीम् अस्माकं सविधे तत्र इदानीम् ईश्वरज्ञानम् अहं प्राप्स्यामि चेत् ईश्वरज्ञानं भवति वा इति चेत् तदनुगुणप्रमाणाभावात् चेत् योगिप्रत्यक्षेण ईश्वरः गृहीतुं शक्यते इति उच्यते। तत्र इति अलौकिकसन्निकर्षः। प्रमाणान्तरेण ईश्वरः ज्ञातुं शक्यते, अनुमानेन ज्ञातुं शक्यते। अनुमानेन इदानीं ज्ञातः, परन्तु अनुमानेन आगतं ज्ञानं न पर्याप्तम्। कस्यचित् हेतुज्ञानं नास्ति चेत् तस्य ईश्वरज्ञानं कथं भवति? न भवति। अथवा इदानीं मया अन्यः कोऽपि विषयः ज्ञेयः इति उच्यते चेत् झटिति इदानीं मम इदानीं पार्थन् महोदयैः किञ्चित् एलेक्ट्रिकल् इंजिनियरिंग् मध्ये किञ्चित् महत् ज्ञायते। लेट् मी नो इट् चेत् इदानीं ज्ञानं भवति वा? तदनुगुणप्रमाणम् आवश्यकम्। अतः तत्र जानाति इत्यादौ किमर्थम् आश्रयत्वे कृतेः आश्रयत्वमर्थः इति उच्यते चेत् तत्र
ज्ञानस्य आश्रयः ज्ञानस्य कृति ज्ञानानुकूलकृतिमान् इति न वक्तुं शक्यते ज्ञानानुकूलकृतिः न भवितुमर्हति सामान्यतः कदाचित् मम एतादृशं ज्ञानं भवतु इति आहार्यरूपं भवेत् स विचारः अन्यः अनुमितौ तत्र अनुमितिप्रकरणे उच्यते सिषाधैषः इति चेत् साक्षात् वह्निं पश्यति तथापि सः अनुमानेन वह्निं साधयेयम् इति चिन्तयति चेत् अनुमानं भवति वा चेत् भवति इति उच्यते अत एव तत्र वाचस्पतिमिश्रेण उच्यते इति तत्र प्रत्यक्षपरिकलितमप्यर्थम् अनुमानेन बुभुत्सन्ते तर्करसिकाः इति तत्र अतीव अद्भुतया शैल्या वदति सः एवं तत्र तदपि वदति न हि करिणीदृष्टे चीत्कारेण तम् अनुमिमते अनुमातारः अत्यन्त भाषा सौष्ठवादिकं सम्यक् वर्तते परन्तु तत्रापि कथं ज्ञायते चेत् वह्निम् अनुमिनुयाम् इति कथं ज्ञायते इति चेत् तत्र तदनुगुणप्रमाणम् एतत् सविधे वर्तते धूमाः धूमस्य ज्ञानम् अनेन प्रत्यक्षतः प्राप्तं तादृशप्रमाणसद्भावात् तत्र वह्निम् अनुमिनुयाम् इति अस्य इच्छा भवति चेत् तदानीम् इच्छायाः उत्तेजकत्वम् इत्यादि विचाराः उच्यन्ते तत्र पक्षताप्रकरणे परन्तु इदानीं किमर्थम् अहं वक्तुम् आगतवान् चेत् तत्र जानामि इति उच्यते चेत् ज्ञानाश्रयः इति उच्यते चेत् ज्ञानाश्रयः कः अहम् नाम कः आत्मा तदानीं तत्र स्पेस् हू इस् दि substrate of the which is the substrate of the knowledge atma is substrate so location ityapi tatra embedded bhavati kalah desha dvayamapi tatra antargato bhavati vishaya अतः जन्यानां कालोपाधित्वं मुहूर्तानां दिगुपाधित्वं तत्र ननु तथापि कालस्य सर्वाधार इत्येतत् अतः तत्र सर्वाधारता प्रयोजककालिकसम्बन्धेन इति लिखति एवं सर्वाधारता प्रयोजकदैशिकविशेषणता सम्बन्धेन इति लिखति ननु तथापि कालस्य सर्वाधारतया सर्वेषां लक्षणानां तत्र अतिव्याप्तिः सर्वेषां यस्य कस्यापि लक्षणम् उच्यतां काले तदागच्छत्येव सर्वाधारः कालः इति उक्तं खलु चेत् अत्रैव आगतम् सर्वाधारता प्रयोजकसम्बन्धभिन्नसम्बन्धेन लक्षणस्य अभिमतत्वात् अतः तत्र सर्वाधारता कुतः चेत् अत्रापि सूक्ष्मः अंशः वर्तते इदानीं काले संख्या वर्तते एकत्व संख्या वर्तते संख्या परिमाण पृथक्त्व संयोग विभागाः इति एते पञ्चगुणाः नवद्रव्यवृत्तिगुणाः इति उच्यते काले संख्या एकत्व संख्या केन सम्बन्धेन वर्तते समवाय सम्बन्धेन वर्तते अतः काले सर्वेपि पदार्थाः कालिकसम्बन्धेनैव वर्तन्ते इति न निर्बन्धः काले सहजतया विद्यमानाः गुणाः कालिकसम्बन्धेन न वर्तन्ते किन्तु समवायसम्बन्धेन वर्तन्ते अतः तत्र सूक्ष्मः विचारः ज्ञेयः एवञ्च प्रकृते समवायसम्बन्धावच्छिन्ना इति दरस्य पृथिवीनिष्ठ गन्धनिष्ठ आधेयतायां निवेशेन एतेषां सर्वेषामपि वारणं भवति जले गन्धः इति प्रतीतिमादाय गन्धस्य जले सद्भावः सद्भावः अपि तत्र अतिव्याप्तिप्रयोजको न भवति इति वारणं क्रियते काले इदानीं कालः इति अथवा अत्र कालः इति कालदिशोः गन्धसद्भावम् आशङ्क्य तस्यापि निराकरणं समवायसम्बन्धावच्छिन्ना इति लक्षणे निवेशेन ज्ञातुं शक्यते सर्वाधारता प्रयोजकसम्बन्धभिन्नसम्बन्धेन लक्षणस्य अभिमतत्वात् समीचीनं वा पृथिवीं विभजते प्रश्नः वर्तते आकाशः देशश्च भिन्नौ इति चेत् आकाशः देशे वर्तते सन् वा इति वक्तुं शक्यते वा आकाशः देशः इति द्वयमपि इण्डिपेण्डेण्ट् स्वतन्त्रद्रव्ये द्वे अपि
विभुनि वास्तवतया द्वयोपि पदार्थौ द्वयोपि द्रव्यपदार्थौ विभु विभू इति वक्तव्यं द्विवचनान्तके। अतः एकस्य अपरस्य च साङ्कर्यादिकं नास्ति। आकाशस्य कृत्यं किं? What is the role of Akasha? What is the role of Dik? Dik is it is space. सर्वस्यापि अवकाशं ददाति। वास्तवतया आकाशः अवकाशः इति कैश्चित् उच्यते, तथा नास्ति। आकाशः शब्दोत्पादन सहकारी, शब्दस्य आश्रयः शब्दोत्पादन सहकारी च इति स्वीकृतं लौकिकदृष्ट्या। एवं क्रियते चेत् तत्र आकाशः मध्ये वर्तते चेदेव एवं शब्दः इति। तत्र द्वयोः एवं भवनेन खलु एवं मेलनेन खलु तत्र शब्दः जायते। अतः तत्र संयोगः अभिघातो नोदनं च शब्दहेतुरिहादिमः शब्दाहेतुर्द्वितीयस्यादिति उच्यते। एवं इति एवं निःशब्दतया उभयोः वस्तुनोः संयोगः भवति चेत् तस्य नोदनम् इति नाम। इति एवं भवति चेत् तत्र अभिघातः इति नाम। इति अभिघातो नोदनं च शब्दहेतुरिहादिमः शब्दाहेतुर्द्वितीयस्य। अभिघातः शब्दहेतु, नोदनं शब्दाहेतु इत्येतत् शब्दस्य अहेतु इति अकारणम् इति न, शब्दस्य कारणं न भवति इत्यर्थः। दिक् देशश्च न भिन्नौ वा? न, दिक् देशः इति समानं। स्पेस् इति टाइम एंड स्पेस इति कालः दिक् इति कालः देशः इति। The role of Akasha is limited to its being the adhara of Shabda. Desha iti space. यथा कालः सर्वाधारः तथा देशः अपि सर्वाधारः खलु? देशः अपि सर्वाधारः। तत्र आकाशस्यापि उभौ आधारौ भवितव्यौ खलु? न न न, आकाश अतएव आकाशः अपि विभुः, कालः अपि विभुः, देशः अपि विभुः। तस्मात् त्रयाणापि विभुत्वात् एकः अन्यत्र वर्तते अन्यः अन्यत्र वर्तते इति न वक्तुं शक्यते। अतएव तत्र जन्यानां कालोपाधित्वम्। जन्यानाम् इत्युक्ते येषां जनिः प्रादुर्भावः जननम् उत्पत्तिर्वर्तते तेषां कालोपाधित्वम्। नित्यानां तु नित्येषु कालिका योगात् इति। अतएव नित्यपदार्थेषु कालिकसम्बन्धः नान्वेति। अतएव जन्यानां कालोपाधि कालः इदानीम् आकाशे कालः वर्तते इति न उच्यते। यद्यपि आकाशः अपि नित्यः कालः अपि नित्यः, आकाशे कालः वर्तते इति वा काले आकाशः वर्तते इति वा न उच्यते। कुतः चेत् नित्येषु कालिका योगात् इति। Okay. These two are totally independent entities, Desha and Kala, and they play different roles. So there is no question of any confusion. Sankaryadinam avakashah nasti. यद्यपि उभयोरपि विभुत्वं तथापि तत्र तयोः परस्पर साङ्कर्यादिकं नास्ति। अतएव आकाशः भूतविशेषः, दिक् इति देशपर्यायः इति तथा स्वीकृतम्। ननु तथापि कालः सर्वाधारता पृथिवीं विभजते। इदानीं प्रश्नस्य उत्तरम् आगतं वा? आगतम्। पृथिवीं विभजते सा द्विविधा इति। नित्यत्वं ध्वंसाप्रतियोगित्वं, ध्वंसप्रतियोगित्वम् अनित्यत्वं। सुलभम्। इदानीं किं नाम अनित्यत्वं, किं नाम नित्यत्वम् इति। नित्यत्वं नाम ध्वंस अप्रतियोगित्वं। ध्वंस चेत् इदानीं एक विद्यमानस्य वस्तुनः यदा नाशः जायते स एव ध्वंसः इति उच्यते। ज्ञायते खलु? अभावः इति उच्यते चेत् त्रैकालिकः नास्ति इति। अतएव
नास्ति इति प्रतीतिसिद्धः भावः अत्यन्ताभावः अग्रे आगच्छति विचारः तत्र ध्वस्तः इति it has been destroyed इति यदि उच्यते तदानीं ध्वंसः इदानीम् इदं वस्तु अत्र वर्तते अहम् इदस्य नाशं करोमि चेत् फोन् दूरवाणी यन्त्रं नष्टं ध्वस्तम् इति उच्यते तदानीं ध्वंसस्य इदं कः ध्वस्तः इति प्रश्ने कृते फोन् ध्वस्तः इति वक्तव्यम् अथवा घटो ध्वस्तः तदानीं ध्वंसस्य प्रतियोगी घटः यः पदार्थः उत्पद्यते सः अवश्यं ध्वंसस्य प्रतियोगी भवत्येव तस्मात् नित्यत्वं ध्वंस अप्रतियोगित्वं ध्वंस प्रतियोगित्वम् अनित्यत्वम् अनित्यत्वं नाम ध्वंसस्य प्रतियोगी भवति चेत् कोऽर्थः कस्मिंश्चित् दिने सः नष्टो भवति प्रश्नः अस्ति वा आम् नित्यत्वं प्रति प्रागभाव प्रतियोगित्वमपि आवश्यकं खलु प्रागभाव प्रतियोगित्वे सति अप्रतियोगित्वे सति ध्वंसा प्रतियोगित्वम् इति कर्तव्यम् इति कुतः चेत् अग्रे ध्वंसे अतिव्याप्तिः प्रागभावे अतिव्याप्तिः इति आगच्छति तत्र साधिः अस्य नित्यवस्तुनः एवं ध्वंसा प्रतियोगित्वम् इति उच्यते चेत् एकत्र कुत्र चेत् अनादिः शान्तः प्रागभावः साधिः अनन्तः प्रध्वंसाभावः अनन्तः चेत् तस्य आदिः अपि न भवेत् परन्तु ध्वंसे एव अतिव्याप्तिः भवति खलु इति प्रश्नः परन्तु एवं रीत्या तत्र कथनं अतीव रुचिरम् एवम् आक्षेपः कृतः तस्य समाधानं ध्वंसभिन्नत्वे सति अति योजनीयम् भावकार्याणां ध्वंसः इति एवं रीत्या एवं ध्वंसे एव अतिव्याप्तिः प्रागभावे एव अतिव्याप्तिः अथवा प्रागभाव प्रतियोगित्वे ध्वंसा प्रतियोगित्वम् इति वक्तव्यम् नो चेत् ध्वंसे अतिव्याप्तिः अथवा प्रागभावे अतिव्याप्तिः एवं रीत्या आशंका वर्तते परन्तु तत्र न को केवलं तत्र काल्पनिकम् अथवा प्यूर्लि रेटारिकल् इति उच्यते खलु तत् रिलै आन् दि वर्ड्स् अलोन् फैन् वास्तवतया सः दोषः वर्तते इति वक्तव्यम् परन्तु भावकार्याणि इति स्वीक्रियते चेत् भावपदार्थेषु इति स्वीक्रियते चेत् पर्याप्तम् मम आशयः कश्चित् भिन्नः घटः एकक्षणे उत्पद्यते तदनन्तरं न ध्वस्यते इति साधु प्रयोगः वा न जानामि ध्वस्यते चेत् सः नित्यम् इति न वक्तुं शक्यते सः नित्यः इति न वक्तुं शक्यते यतः उत्पन्नः पदार्थः कदाचित् नष्टो भवेदेव एवं प्लास्टिक् इति स्वीक्रियतां यद् उत्पन्नं चेत् कदापि नष्टं भवति इति स्वीक्रियताम् तथा नास्ति किमर्थमिति अवयवी इति स्वीक्रियते चेत् सः अनित्यः एव प्लास्टिक् इति पदार्थः भूतपदार्थः यः वर्तते इट् विल् नाट् डिसिण्टिग्रेट् इति तु bio इट्स् नाट् बायोडिग्रेडेबल् इति सुविचारः वर्तते इदानीम् अस्माभिः किमुच्यते चेत् इट्स् एन् अवयवः इत्येतत् इदानीं भवद्भिः एवं टेक् सिसर्स् एण्ड् कट् इट् तदानीं घटः अस्ति वा न वा अथवा स्लेड्ज् हैमर् स्वीकृत्य अतीव वेगेन एवं ताडनं क्रियते चेत् तत्र भिन्नभिन्नं भवति भिन्नभिन्न तत्र किं तस्य किमुच्यते स्माल् पीसस् इति घटस्य कोऽपि शब्दः वर्तते लोष्ट इत्येतत् केवलं एतत् किं नारिकेल तस्य उपरि किमुच्यते அதுக்கு என்ன சொல்றது தமிழ்ல என்ன சொல்றேன் கொட்டாங்கச்சி கொட்டாங்கச்சி तस्य खण्डः एव लोष्टः इत्युच्यते समलोष्टाश्मकाञ्चनः इति काष्ठलोष्टादिकम् इति इत्यादिषु उच्यते लोष्टः परन्तु तत्र
घटस्य भङ्गानन्तरं नोष्टत्वावस्था इति उच्यते चेत् तत्र स्माल् पीसस् अल्पखण्डाः दृश्यन्ते खलु तद्वत् अत्र तत्र घटः नष्टः भवत्येव पुनः लोष्टस्यापि भङ्गः भवति वा इदानीं प्लास्टिक् घटः स्वीक्रियते चेत् तस्य बायोडिग्रेडेबल् भवति वा न वा चेत् कदाचित् मया एवं चिन्त्यते if it is heated then it will get disintegrated. सत्यं सत्यम् अत्र तु ध्वंस अप्रतियोगित्वं यत्र वर्तते प्रायेण तत्र प्रागभाव अप्रतियोगित्वमपि वर्तते इति स्वीकर्तव्यम् भावकार्ये सर्वत्रापि उत्पत्तिमान् इति उच्यते चेदपि अनित्यः एव नाशरहितः इत्युच्यते चेदपि अनित्यः एव एकत्र अस्माभिः तत्र अपवादः प्राप्यते प्रागभावविषये ध्वंसविषये परन्तु भावस्थले उक्तम् इति उच्यते चेत् पर्याप्तम् अवगतम् उत्पत्तिरस्ति चेत् नाशः भवत्येव नाशः अस्ति चेत् तस्य तदुत्पन्नं स्यादेव नित्यत्वं ध्वंसप्रतियोगित्वं ध्वंसप्रतियोगित्वम् अनित्यत्वम् अग्रे पुनस्त्रिविधा प्रकारान्तरेण विभजते पुनरिति आत्मनः भोगायतनं शरीरम् सविचारः श्वः भवति।